नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे अद्य 91तमेऽध्याये पाठे सर्वेषां श्रोतॄणां स्वागतम् अस्ति। विगते पाठे इट किट कटि गतौ इति त्रयाणां धातूनां रूपाणि उक्तानि। तत्र अन्तिमे कटि इत्यत्र ईदित्वम् ईकारस्य इत्संज्ञा ईडनिषेधार्थं वर्तते। श्विदितो निष्ठायाम् इति सूत्रेण निष्ठासंज्ञके प्रत्यये ऋणः निषेधो भवति ईदित्वात् इति ग्रन्थकारमतम्। अन्ये तु कटि इति ह्रस्वेकारान्तम् ईदितं मन्यन्ते। तेषां मते ईदित्वात् नुमि कण्ठ इति धातुः तस्य कण्ठति च कण्ठ कण्ठिता इत्यादीनि रूपाणि अपि विगते पाठे उक्तानि। तत्र द्वौ धातु प्रश्लिष्टौ वर्तेते इत्यपि मतम्। एकः ह्रस्वः अपरः दीर्घः। इमौ कटि इत्यत्र द्वौ धातु प्रश्लिष्टौ स्तः। अतः कटि इत्यत्र धातुत्रयं जातम्। एकः कटि इति ईदित्वा अपरः कटि इति ईदित्वा तत्रैव इः ईश्च द्वौ धातु वर्तेते प्रश्लिष्टौ। कटि ई अथवा कटि ई। इदानीं प्रश्लिष्टयोः धात्वोः रूपाणि वक्तव्यानि सन्ति। तत्र ह्रस्वः इकारः धातुः भवतु दीर्घो वा इकारः धातुः, द्वयोः अपि धातुओः रूपाणि लिटं विहाय अन्येषु सर्वेषु समानानि एव भवन्ति। तथा हि लटि लकारे ह्रस्वः इ धातुः अस्ति, तस्मात् लटि तिपि शपि शपि परे धातोः इकारस्य गुणे एकारे अयादेशे किं रूपं भवति? अयति। तथैव दीर्घस्यापि दीर्घः यः इ धातुः, तस्मात् लटि तिपि शपि शपि परे धातोः ईकारस्य गुणे एकारे ह्रस्वः इकारः भवतु दीर्घो वा ईकारः, गुणस्तु उभयोः स्थाने एक एव भवति एकारः। ईकारस्य गुणे एकारे अयादेशे किं रूपं भवति? अयति। लटि लकारे द्वयोः अपि धातुओः रूपाणि भवन्ति अयति अयतः अयन्ति अयसि अयथः अयथः अयामि अयावः अयामः। लिटि द्वयोः धात्वोः रूपेषु भेदो वर्तते। तथा हि प्रथमं ह्रस्वः इ धातुः ग्राह्यः, तस्मात् धातोः लिटि लिटः स्थाने प्रथम पुरुषैकवचने तिपि तिपः स्थाने नलादेशे अनुबंधलोपे इ अकारे परे इकारस्य यणि प्राप्ते यणं बाधित्वा इयङादेशे प्राप्ते तमपि बाधित्वा द्विर्वचने च इत्यनेन द्वित्वे कर्तव्ये द्वित्वनिमित्ते अचि परे अजादेशो न भवति, प्रथमं द्वित्वं भवति इति इ धातोर् द्वित्वे इ आ। नलि परे धातोः इकारस्य अचो इणिति इति वृद्धौ ऐकारे ऐकारस्य स्थाने नलि अकारे परे अयादेशे इ आय। अभ्यासे यः इकारः तस्य अभ्यासस्य सवर्णे इति
असवर्णे अचि परे इयंग आदेशे इय आय सम्मेलने इयाय इति रूपम् एक वचने। द्विवचने तु इ अतुष अत्र अतुषः कित्वात् धातोः गुणो वा वृद्धिर्वा न भवति। वृद्धिस्तु प्राप्तैव न णित्वाभावात् गुणः प्राप्तः सोऽपि किमिति च इति निषिध्यते। तर्हि इ अतुस् इत्यवस्थायां धातुवोः इकारयोः स्थाने धातुः यः इकारः तस्य द्वित्वे कृते प्रयोगद्वयं जातम् इ तयोः इकारयोः स्थाने सवर्ण दीर्घे प्राप्ते। किंच उत्तरखंडे यः इकारः तस्य यणादेशं बाधित्वा अचिष्णु धातु भ्रुवाम् इति सूत्रेण यङादेशे प्राप्ते तमपि बाधित्वा एरनेकाचो संयोग पूर्वस्य इत्यनेन यणि प्राप्ते। किं विधेयम् अंतरंगत्वात् सवर्ण दीर्घो विधेयः अथवा यण विधेयः तत्र वक्तव्यं वारणादांगम वल्यः इति परिभाषया सवर्ण दीर्घः द्वयोः इकारयोः स्थाने प्राप्तः सः वारण कार्यं वर्तते। यच्च अजादौ प्रत्यये परे इकारस्य यण प्राप्तं तत् अंग कार्यं वर्तते। अतः सवर्ण दीर्घं वारणं बाधित्वा अंग कार्यं भवति यणादेशः। उत्तरखंडे यः इकारः तस्य स्थाने यणादेशे यकारे जाते किं रूपं जातम् इ य अतुस्। इदानीम् अभ्यासस्य तु यङादेशो भवितुं नार्हति यतोहि परः अच एव नास्ति। कः अस्ति यकारः हल्। अतः यङादेशाभावात् इ य अतुस् वर्ण सम्मेलने इ अतुस् ऋत्वे विसर्गे इ अतुः इति रूपं सिद्धम्। अवगतम्? इ अतुः इति रूपं कथं सिद्धम्? इ अतुस् इत्यत्र सवर्ण दीर्घं बाधित्वा वारणादांगम बलीय इति परिभाषया इकारस्य उत्तरखंडस्य यणि कृते इ अतुः एवं बहुवचने युः। मध्यम पुरुषैक वचने थलः शिवादेशः या थल तस्य पित्वात् कित्वा भावात् तस्मिन् परतः उत्तरखंडे धातोः इकारस्य गुणो भवति। थलः क्रादिनियमात् इडागमः प्राप्तः नित्यं तस्य बाधं कृत्वा अचस्तास्वत् फल्यनितो नित्वम् इति इन निषेधः प्राप्तः तमपि बाधित्वा ऋडितो भारद्वाजस्य इति भारद्वाज नियमेन इड् विकल्पे न भवति। इट् पक्षे एकारस्य अयादेशे अभ्यासे इकारस्य अभ्यासस्य असवर्णे इति असवर्णे अचि अकारे परतः इयङि रूपं भवति इयैथ। इडागमा भावे तु धातोर गुणे एकारः जातः। एकारे परे अभ्यासे यः इकारः तस्य अभ्यासस्य असवर्णे इति इयङादेशो भवति। इयङादेशे कृते रूपं जातम् इय ए थ सम्मेलने इयेथ। एवं च रूपद्वयम् भारद्वाज नियमेन इड् विकल्पात् थलि रूपद्वयम् इयैथ इयेथ। मध्यम पुरुषे द्विवचने बहुवचने च यथा प्रथम पुरुष द्विवचन बहुवचनयोः तथैव कार्यम् इयथुः इय। उत्तम पुरुषैक वचने अणलः विकल्पेन णित्वात् इयाय इयय इति रूपद्वयम्। णित्वपक्षे वृद्धिः णित्वाभावे गुणः। वश्मसोः व म इति आदेशयोः जातयोः स्थाने व म इत्यादेशयोः जातयोः तयोः क्रादिनियमात् नित्यं
इडागमे इ इ इव इ इ इम इत्यत्र सवर्ण दीर्घं बाधित्वा वारणादांगम बलीय इति परिभाषया उत्तरखंडे इकारस्य किं भवति एरने काचो संयोग पूर्वस्य इत्यनेन यण भवति यणि कृते रूपं भवति इव इम एवं च ह्रस्वस्य इ धातोः रूपाणि जातानि लिटि लकारे इयाय इयतुः इयुः इयैथ इयेथ इयथुः इय इयाय इयय इव इम परंतु दीर्घः यः इकारः धातुः सः इकारः इच् वर्तते दीर्घश्च वर्तते व्यपदेशिबद्ध भावेन धातुः गुरुमान दीर्घ गुरु भवति गुरुमान जातः इजादि ही जातः व्यपदेशिबद्ध भावेन इकारः इच् अस्ति तस्य व्यपदेशिबद्ध भावेन इजादित्वम् इकारः गुरुः अस्ति तस्य विपदेशिबद्ध भावेन गुरुमत्वं च इजादि गुरुमान यो धातुः इ इति धातुः तस्मात् धातुः लिटि लकारे इजादेश्च गुरुमतो नृच्छः इति आम प्रत्यय भवति तस्मिन् परे इकारस्य धातोः गुणे अयादेशे अयाम इति रूपम् आमः इति लिटो लोके क्रीलिट् भूलिट् अस्लिट् एतेषाम् अनुप्रयोगे अयांचकार अयाम बभूव अयामास इत्यादीनि रूपाणि भवन्ति अयं रूपभेदः अस्ति ह्रस्वस्य दीर्घस्य च धातोर्मध्ये किन्तु अन्येषु लकारेषु कश्चन भेदो नास्ति यतो हि शपि परे वा तासि परे वा स्य प्रत्यये परे वा सिच् परे वा सर्वत्र गुणो भवति स गुणः यथा ह्रस्वस्य इकारस्य एकारः तथैव दीर्घस्यापि इकारस्य एकारो भवति अतो यथा लटि अयति इति रूपं समानं तथैव लुटि एता एतारौ एतारः लिटि एष्यति एष्यतः एष्यन्ति लोटि अयतु अयतात् अयताम् अयन्तु लङि आडागमे आटश्च इति वृद्धौ आयत आयताम् आयन् विधिलिङि अयेत अयेताम् अयेयुः आशीर्लिङि ईयात् ह्रस्वः यः इकारः तस्य अकृत सार्वधातुकयोर् दीर्घः इति यकारादौ प्रत्यये परे दीर्घः भवति दीर्घः यः इकारः स दीर्घः अस्त्येव तथापि तस्यापि अकृत सार्वधातुकयोर् दीर्घः इति क्रियतां दीर्घः दीर्घस्य इकारस्य दीर्घः इकार एव अतः रूपं समानं भवति किम् इयात् इयास्ताम् इयासुः लुङि आडागमे आटश्च इति वृद्धौ ऐषीत् ऐष्टाम् ऐषुः लिङि ऐष्यत् ऐष्यताम् ऐष्यन् लिटं लकारं विहाय अन्येषु सर्वेषु लकारेषु द्वयोः धातवोः रूपाणि सर्वाणि समानानि एव भवन्ति एवं प्रकारेण प्रश्लिष्टयोः धातवोः इ ई अनयोः अपि रूपाणि निगदितानि अतः अग्रे गन्तव्यम् इकारः शोधितो निष्ठायाम् इति निषेधार्थः इति उक्तमेव केचित्तु इदितं मत्वा नुमि कृते कण्टति इत्यादि वदन्ति अस्यापि अर्थः कृतः अन्ये च इ इति प्रश्लिष्य अयति लटि इयाय इयतुः इयुः इयैथ इयेथ इयाय इयय इत्यादीनि रूपाणि ह्रस्वस्य हि धातोः लिटि लकारे उक्तानि दीर्घस्य तु इजादेश्च इति आमि अयांचकार इति उदाहरन्ति सर्वाणि रूपाणि उक्तानि एव अग्रे मडि भूषायां भूषा अलङ्करणं किमपि प्रष्टव्यम् अस्ति परस्परं वार्ता विधीयते कापि शंका वर्तते अस्ति तर्हि प्रश्नः अस्ति तर्हि वक्तव्यः समाधास्यते
भूषायाम् अलङ्कारे अर्थे वर्तते मडि इति इदित् धातुः इदित्वात् नुमि मण्ड इति धातुर्भवति रूपाणि लटि मंडति लिटि ममण्ड लुटि मंडिता लिटि मंडिष्यति लोटि मंडतु लङि अमण्डत विधिलिंगि मंडेत आशीर्लिंगि मंड्यात् लुङि अमण्डित लृङि अमण्डिष्यात् कुडि वैकल्ये विकलतायां विकलस्य भावः वैकल्यम् इदित्वात् नुमि लटि कुंडति लिटि चुकुंड लुटि कुंडिता लिटि कुंडिष्यति लोटि कुंडतु लङि अकुंडात् विधिलिंगि कुंडेत आशीर्लिंगि कुंड्यात् लुङि आशीर्लिंगि कुंड्यात् लुङि अकुंडित लृङि अकुंडिष्यात् कुंडते इति तु दाहे गतम् पूर्वं कुटि दाहे इति आत्मनेपदिषु धातुः उक्तः तस्य कुंडते कुंडेते कुंडन्ते इत्यादि निरूपाणि भवन्ति अर्थभेदः अस्ति पदभेदः अस्ति दाहे अर्थे आत्मनेपदी वर्तते अभूषायाम् अर्थे परस्मैपदी वर्तते मूड रूढ मर्दने एतौ धातु मर्दने अर्थे वर्तेते मूढ धातोः रूपाणि लटि मूडति लिटि मुमोड मुमुडतु मुमुडुः लुटि मोडिता लिटि मोडिष्यति लोटि मोडतु लङि अमोडत विधिलिंगि मोडेत आशीर्लिंगि मुद्यात् लुङि अमोडित लृङि अमोडिष्यात् रूढ धातोः लटि प्रोडति लिटि पुप्रोड पुप्रुडतु पुप्रुडुः लुटि प्रोडिता लिटि प्रोडिष्यति लोटि प्रोडतु लङि अप्रोडत विधिलिंगि प्रोडेत आशीर्लिंगि प्रुड्यात् लुङि अप्रोडित लृङि अप्रोडिष्यात् चूडी अल्पी भावे चूडी धातु इदित वर्तते इदित्वात् नुमि चुंड भवति लटि चुंडति लिटि चुचुंड लुटि चुंडिता लिटि चुंडिष्यति लोटि चुंडतु लङि अचुंडत विधिलिंगि चुंडेत आशीर्लिंगि चुंड्यात् लुङि अचुंडित लृङि अचुंडिष्यात् मुडि खंडने इदित्वात् नुमि मुंड धातुः तस्य रूपाणि लटि मुंडति लिटि मुमुंड लुटि मुंडिता लिटि मुंडिष्यति लोटि मुंडतु लङि अमुंडत विधिलिंगि मुंडेत आशीर्लिंगि मुंड्यात् लुङि अमुंडित लृङि अमुंडिष्यात् पुडि च इत्येके केचन मुडि इत्यनेन सह पुडि इत्यपि धातुं पठन्ति पुडि धातोः रूपाणि लटि पुंडति लिटि पुपुंड लुटि पुंडिता लिटि पुंडिष्यति लोटि पुंडतु लङि अपुंडात् विधिलिंगि पुंडेत आशीर्लिंगि पुंड्यात् लुङि अपुंडित लृङि अपुंडिष्यात् रुटि लुटि स्तेय स्तेयं चौर्यं चौर्य अर्थे वर्तते एतौ धातु वर्तेते उभावपि इदितौ स्तः नुमागमे रुंट लुंट इति धातुर्भवति रुंट धातोः रूपाणि लटि रुंटति लिटि रुरुंट लुटि रुंटिता लिटि रुंटिष्यति लोटि रुंटतु लङि अरुंटत विधिलिंगि रुंटेत आशीर्लिंगि रुंट्यात् लुङि अरुंटित लृङि अरुंटिष्यात् एवं लुटि धातोः लटि लुंटति लिटि लुलुंट लुङि लुटि लुटि लुंटिता लिटि लुंटिष्यति लोटि लुंटतु लङि अलुंटत विधिलिंगि लुंटेत आशीर्लिंगि लुंट्यात् लुङि अलुंटित लृङि अलुंटिष्यात् रुठि लुठि इत्येके रुटि लुटि इति ठकारान्तौ स्तः केचित् इमौ धातु ठकारान्तौ पठन्ति रुठि लुठि इदित्वात् नुमागमे रुण्ठ लुण्ठ रूपाणि तथैव भविष्यन्ति रुठि धातोः लटि रुण्ठति लिटि रुरुण्ठ लुटि रुण्ठिता लिटि रुण्ठिष्यति लोटि रुण्ठतु लङि अरुण्ठात् विधिलिंगि रुण्ठेत आशीर्लिंगि रुण्ठ्यात् लुङि अरुण्ठित लृङि अरुण्ठिष्यत् तथैव लुटि धातोः लटि लुण्ठति लिटि लुलुण्ठ लुटि लुण्ठिता लिटि लुण्ठिष्यति लोटि लुण्ठतु लङि अलुण्ठात् विधिलिंगि लुण्ठेत आशीर्लिंगि लुण्ठ्यात् लुङि अलुण्ठित लृङि अलुण्ठिष्यात् अस्य धातोः प्रयोगः विशेषेण भवति लुण्ठन लुण्ठति लुण्ठकाः गौराः हिंदी भाषायां भवति लूटना
स्तेयम चौर्यम लूटना, लूटपाट। संस्कृत भाषायां ठकारान्तस्य प्रयोगः, हिंदी भाषायां टकारान्तस्य प्रयोगः। अग्रे केचित् किमस्ति, रुडि लुडि इति अपरे अन्ये डकारान्तौ अपि धातु पठन्ति। रुडि लुडि यदि त्वात्नोमि रुण्डति लुण्डति, लिटि रुरुण्डा लुलुण्डा, लुटि रुण्डिता लुण्डिता, लिटि रुण्डिष्यति लुण्डिष्यति, लोटि रुण्डतु लुण्डतु, लङि अरुण्डत अलुण्डत, विधिलिङ्गि रुण्डेत लुण्डेत, आशीर्लिङ्गि रुण्ड्यात लुण्ड्यात, लुङि अरुण्डीत अलुण्डीत, लिङि अरुण्डिष्यत अलुण्डिष्यत। स्फुटिर विशरणे इरित् धातु अस्ति, इरित्वस्य फलं लुङि श्लेष स्थाने अङ्गादेशः। किमस्ति सूत्रम्, इरितो वा विकल्पेन श्लेष अङ् भवति, पक्षे सिच् भवति। लटि स्फोटति लघुपदः धातुः अस्ति, उपधागुणो भवति। लिटि पुस्फोट पुस्फुटतु पुस्फुटुः, लुटि स्फोटिता लिटि स्फोटिष्यति, लोटि स्फोटतु लङु अस्फोटत्, विधिलिङ्गि स्फोटेत, आशीर्लिङ्गि स्फुट्यात्, लुङि अस्फोटित, लिङि अस्फोटिष्यात्। लुङि लकारे अस्फुटित इति सिजादेश पक्षे, अङ्गादेश पक्षे अस्फुटत् इति रूपम्। अङ्गित वर्तते, ङित्वात् तस्मिन् परे गुणस्य निषेधो भवति, किङ् च इति। अतः अङ्गि अस्फुटत्, सिचि अस्फुटित इति रूपद्वयम्। अग्रे स्फुटि इत्यपि केचित्, अन्ये स्फुटिर इति इरितं धातुं न मत्वा इरितं धातुं वदन्ति। स्फुटि इति त्वात्नोमि स्फुण्ट भवति, तस्य रूपाणि लटि स्फुण्टति, लिटि पुष्फुण्टा, लुटि स्फुण्टिता, लिटि स्फुण्टिष्यति, लोटि स्फुण्टतु, लङि अस्फुण्टात्, विधिलिङ्गि स्फुण्टेत्, आशीर्लिङ्गि स्फुण्ट्यात्, लुङि अस्फुण्टित, लिङि अस्फुण्टिष्यात्। यदि त्वात्मं स्फुण्टति। पठ व्यक्तायां वाचि, नितरां प्रसिद्ध अयं धातु। प्रयोग बहुलम् अस्ति अस्य धातोः। पठ यद्यपि बहुनादीशे, तथापि पठ पुत्र व्याकरणं, स्वजनः श्वजनो माभूत्, सकलं शकलं, सकृत् छकृत्। दन्त सकारस्य स्थालभ्य सकारस्य च भेदेन अर्थभेदो भवति। स्वजनः आत्मीयो जनः, श्वजनः कुक्कुरः, श्वा कुक्कुरः भवति। स्वजनः श्वजनो मा भूत्। केन ज्ञायते कस्मिन् अर्थे स्वजनः इति प्रयोगः, कस्मिंश्च अर्थे श्वजनः इति व्याकरणेन ज्ञायते। सकलं शकलं, सकलं सर्वं, शकलं खण्डः। सकृत् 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 एकवारं, शकृत् विष्ठा, एवम् अर्थभेदः अस्ति। पठधातोः प्रयोगाः लटि पठति पठतः पठन्ति, पठसि पठथः पठथ, पठामि पठावः पठामः। लिटि पपाठ पेठतु पेठुः, पेठिथ पेठतु पेठ, पपाठ पपठ, पेठिव पेठिम। लुटि पठिता पठितारौ पठितारः, पठितासि पठितास्थः पठितास्थः, पठितास्मि पठितास्वः पठितास्मः। लिटि पठिष्यति पठिष्यतः पठिष्यन्ति, पठिष्यसि पठिष्यथः पठिष्यथः, पठिष्यामि पठिष्यावः पठिष्यामः। लोटि पठतु पठतात्,
पठताम पठन्तु, पठ पठतात्, पठतं पठत, पठानि पठाव पठाम। लंगी अपठत अपठतम अपठन, अपठः अपठतम अपठत, अपठम अपठाव अपठाम। विधिलिंगी पठेत पठेताम पठेयुः, पठे पठेतम पठेत, पठेयम पठेव पठेम। आशीर्लिंगी पठ्यात् पठ्यास्ताम पठ्यासुः, पठ्याः पठ्यास्तम पठ्यास्त, पठ्यासम पठ्यास्व पठ्यास्म। लुङि वृद्धि पक्षे अपाठित अपाठिष्टाम अपाठिषुः, अपाठी अपाठिष्टम अपाठिष्ट, अपाठिषम अपाठिषुव अपाठिस्म। वृद्ध्यभावे अपठित अपठिष्टाम अपठिषुः, अपठी अपठिष्टम अपठिष्ट, अपठिषम अपठिष्व अपठिस्म। लिंगी अपठिष्यत् अपठिष्यताम अपठिष्यन्, अपठिष्यः अपठिष्यतम अपठिष्यत, अपठिष्यम अपठिष्याव अपठिष्याव। यदि त्वं परिश्रमेण अपठिष्यः तर्हि नूनं परीक्षायां सफलो भविष्यः। वठ धातोः अग्रे वठ स्थौल्ये स्थूली भावे, वठ धातोः रूपाणि लटि वठति, लिटि ववाठ ववठतु ववठु। एत्वाभ्यास लोपौ न भवतः वादित्वात्। ववठिथ ववठथु ववठ, ववाठ ववठ ववठिव ववठिव। लुटि वठिता, लिटि वठिष्यति, लोटि वठतु, लङि अवठत्, विधिलिंगी वठेत्, आशीर्लिंगी वठ्यात्, लुङि अवाठित अवठित, लिंगी अवठिष्यत्। मठ मद निवासयोः, मदे अर्थे अपि निवासे अर्थे अपि। मठन्ति निवसन्ति जनाः यत्र स मठः, घटः पटः मठः। मठे जनाः निवसन्ति। मठ धातोः रूपाणि लटि मठति, लिटि ममाठ मेठतु मेठु। अस्य हेत्वाभ्यास लोपो भवतः। लुटि मठिता, लिटि मठिष्यति, लोटि मठतु, लङि अमठत, विधिलिंगी मठेत, आशीर्लिंगी मठ्यात्, लुङि अमाठित अमठित, लिंगी अमठिष्यत्। कठ कृच्छ जीवने, काठिन्येन जीवन निर्वाहे अर्थे भवति। कठ धातु, कठ धातोः रूपाणि लटि कठति, लिटि चकाठ चकटथु चकठुः। यतो अभ्यास लोपौ न, यतो हि ककारस्य अभ्यासे कुहोस्तु इति चुत्वं भवति। ककारस्य चुत्वं चकारः, चकारस्य पुनः चर्त्वं चकारः। लुटि कठिता, लिटि कठिष्यति, लोटि कठतु, लङि अकठत, विधिलिंगी कठेत, आशीर्लिंगी कठ्यात्, लुङि अकाठित अकठित, लिंगी अकठिष्यात्। रठ परिभाषणे, रट इत्येके, रटने अर्थे परिभाषणम। रट धातु पूर्वमपि गतः। लटि रठति, लिटि रराठ रेठतु रेठुः, लुटि रठिता, लिटि रठिष्यति, लोटि रठतु, लङि अरठात्, विधिलिंगी रठेत, आशीर्लिंगी रठ्यात्, लुङि अराठित अरठित, लिंगी अरठिष्यात्। हठ प्लुति षठत्वयोः, प्लुतौ अर्थे प्लवने अर्थे, षठत्वे च अर्थे दुर्व्यवहारे। हठ धातोः रूपाणि लटि हठति, लिटि जहाठ जहठतु जहटु, लुटि हठिता, लिटि हठिष्यति, लोटि हठतु, लङि अहठात्, विधिलिंगी हठेत, आशीर्लिंगी हठ्यात्, लुङि अहाठित अहठित, लिंगी अहठिष्यात्।
बलात्कारे इत्येके अठति जहाठ रूठ लूठ उठ उपघाते उपघाते प्रतिघाते रूठ लूठ उठ त्रयोपि लघुपदाः सन्ति अतः लघुपदत्वात् त्रयाणां गुणो भवति उपधा गुणः लटि रोठति लोठति ओठति सहैव त्रयाणां रूपाणि उच्यन्ते लिटि रुरोठ रुरुठतुः रुरुठुः लुलोठ लुलुठतुः लुलुठुः उठ धातोः उवोठ ऊठतुः ऊठुः लुटि रोठिता लोठिता ओठिता लिटि रोठिष्यति लोठिष्यति ओठिष्यति लोटि रोठतु लोठतु ओठतु लंगी अरोठत अलोठत औठत अडागमे आटस्थ इति वृद्धौ विधिलिंगी रोठेत लोठेत ओठेत आशीर्लिंगी रुठ्यात लुठ्यात उठ्यात लुंगी अरोठित अलोठित औठित लिंगी अरोठिष्यत अलोठिष्यत औठिष्यत ऊठ इत्येके केषाञ्चित् मते उठ इति धातुः दीर्घोपधा ऊठ इति वर्तते तेषां मते लटि उठति लिटि इजादित्वात् गुरुत्वात् गुरुमत्वाच्च आम प्रत्यये उठांचकार उठां बभूव उठामास इति रूपाणि लुटि उठिता लिटि ओठिष्यति लोटि ऊठतु लंगी औठात विधिलिंगी उठेत आशीर्लिंगी उठ्यात लुंगी औठीत लिंगी औठिष्यात् अत्रैव पाठविरामो विधेयः। ओम शांति शांति शांति।